भविष्यपुराणम् उत्तरपर्व सप्तविंशत्यधिकशततमोऽध्यायः। वापीकोप तडागोत्सर्गविधिवर्णनम्। युधिष्ठिरोवाच तडागोत्सर्जने देव विधिं विधिविदाम्बर कथयस्व महाभाग मम देवके नन्दन। वापीकोपोदकानाञ्च के मन्त्रा परिकीर्तिताः के ऋत्विजोऽत्र के यूपाः कर्तव्या कुण्डमण्डपे। दानं किमत्र निर्दिष्टं बलयज्ञे प्रकीर्तिताः कस्मिन् काले कथं कुर्यात् इत्येतत् सकलं वद। श्रीकृष्णोवाच साधु साधु महाबाहो यन्मां त्वं परिपृच्छसि तडागवापीकोपानाम् उत्सर्गं कथयामि ते। निष्पन्ने बद्धपालिके सर्वोद्भेदविवर्जिते सोपानपङ्क्तिसहिते पाषाणे सर्वतश्चिते। तस्मिन् सलीलसम्पूर्णे कार्तिके वा विशेषतः तडागस्य विधिकार्यः स्थिरनक्षत्रयोगतः। मुनय केचिद् इच्छन्ति व्यतीते चोत्तरायणे न कालनियमो ह्यत्र प्रमाणं सलीलं यतः। तडागपालशीर्षेतो मण्डलं कारयेच्छुभम् 10-12 हस्तं च चतुर्द्वारं सुविस्तृतम्। तोरणानि तु 4 चतुर्दिक्षु विचक्षणैः अश्वत्थोदुम्बुरप्लक्षवटशाखामयानि च नानावर्णास्तु परितः पताका परिकल्पयेत्। मध्ये महाध्वजकार्यः पञ्चवर्णसुशोभनः। चतुर्हस्ता भवेद्विधि मध्ये पञ्चकराथवा यजमानप्रमाणेन मध्ये यूपेन शोभिता। कदम्बाश्वत्थपालाशवैकङ्कतमयः शुभः ब्राह्मणस्यास्य निर्दिष्टो योपश्रुतिविचक्षणैः। न्यग्रोधबिल्वजप्रोक्तः क्षत्रियाणां च खादिरः वैश्यस्योदुम्बरमयो मध्वर्जुनसमुद्भवः। बिभीतकोदुम्बरजः शाकशाल्मली सम्भवः शूद्रस्य युपो निर्दिष्टः सरदारुमयोऽथवा। लोकपालाष्टकं तत्र रजसा च विलेखयेत्। ब्रह्मा विष्णुश्च रुद्रश्च कमलाच्चाम्बिका तथा। सावित्री सहिता कार्या पुष्पधूपैरथार्चयेत्। कुर्यात् कुण्डानि 4 चतुर्दिक्षु विचक्षणः। मेखलात्रययुक्तानि हस्तमात्राणि सर्वतः हेमालङ्कारिणः कार्या होतार 16 आहताम्बरसंवीताः स्रक्चन्दनविभूषिताः स्थापकाश्छात्रविहिता वेदाङ्गपारगाः। इतिहासपुराणज्ञाः प्रियवाचो न सूयकाः मृण्मयानि च पात्राणि ताम्राणि स्रुवं तथा
व्यञ्जनानि च कार्याणि होमार्थं समेधस्तिलाः ग्रहयज्ञविधानेन होमकार्यो विजानत वेद्याधिवासितानां च सुराणां होम इष्यते वारुणैस्तु तथा मन्त्रैर्होतव्यं पुष्टिवर्धनम् इन्द्रादिलोकपालानां पूर्वादिक्रमयोगतः बलिं दद्याच्च तल्लिङ्गैर्मन्त्रैः सर्वार्थसिद्धये द्वारेषु कलशान् दद्यात् स हिरण्यान् स पल्लवान् अश्वत्थपल्लवैकार्याः शुभाश्चन्दनमालिकाः सौवर्णं कारयेत् कौर्मं ताम्रेण मकरं तथा रजतेन तथा मत्स्यं त्रप्पुणा दर्दूरं तथा शिशुमारजलौकाञ्च रजतेनैव कारयेत् सर्वानपि यथास्थानं ताम्रपात्र्यां निधापयेत् एषा प्रतिष्ठा नामीति मन्त्रेणामन्त्रये च तान् योपप्रतिष्ठा कर्तव्या वेदोक्तविधिना ततः कुङ्कुमेन समालभ्य पुष्पैर्धूपैः समर्चयेत् वस्त्रयुग्मेन सम्पूज्य नैवेद्यादि यथाक्रमम् ततो द्विजातिप्रवरः श्रपयित्वा चरुं नवम् ततश्चाग्न्याहुतिर्दद्यात् भूर्भुवस्वरीतिक्रमात् ततश्चावाहयेत् देवं वरुणं सरितं पतिं वादित्रघोषैर्गीतैश्च गन्धमाल्यानुलेपनैः श्वेतेनैव तो वस्त्रेण शिरोवेष्टं तु कारयेत् आदाय ताम्रपात्रीं तु ब्रह्मघोषपुरःसरः अप्रमाणं जलं गत्वा वरुणाय निवेदयेत् त्वं वरुण इति मन्त्रेण जलमध्ये प्रवाहयेत् यच्चान्यद्वस्त्रबीजानि तत्सर्वं मज्जयेत् जले तारयेच्च ततो धेनुं दक्षिणाय उदग्व्रजेत् गोशिरोवेष्टनं कुर्यात् सति वस्त्रे तु बुद्धिमान् लाङ्गलस्याग्रमादाय अवतीर्य ततो जलम् ज्ञातिभिः सहितः कर्ता सभार्यश्चावगाहयेत् ततोऽवतीर्य सलिलात् दत्त्वा गां ब्राह्मणाय तां शक्त्या च दक्षिणां दद्यात् एवं विप्रान् विसर्जयेत् सामान्यं सर्वभूतेभ्यो मया दत्तमिदं जलम् एवं जलाञ्जलिं क्षिप्त्वा पूजयेत् जलमातरः तोष्यकर्मकरा सर्वे कुद्दालानि च पूजयेत् अवारितं तु दातव्यं मन्त्रपूर्वं दिनत्रयम् एकाहं च यथाशक्त्या वित्तशाट्यं न कारयेत् गोसहस्रं तदर्धं वा तस्यार्धमथवापि वा शतमर्धशतं वापि पञ्चविंशतिमेव च तासामभावे गां दद्यात् सवत्सां कांस्यदोहनाम् एष राजंस्तडागस्य विधिस्ते परिकीर्तितः वापि कोपविधानं च कथयामि तथा परम्
कुण्डमण्डपसंभारभूषणाच्छादनादिकं तडगविधिवत् कुर्यात् द्युपगोत्तरणादिकम् अकालमूलान् कलशान् वापि कोणेषु दापयेत् तीर्थोदकसमयुक्तान् सितचन्दनचर्चितान् सितवासो युगच्छन्नान् समाल्यान् रत्नगर्भिणः श्रपयित्वा चरुं तत्र यावन्मात्रो यथाविधि चतस्र आहुतिर्दद्यात् भूर्भुवस्वरिति क्रमात् ग्रहहोमं प्रकुर्वीत शान्तिपुष्टिविवर्धनम् वरुणाय बलिं दद्याल्लोकपालेभ्य एव च वरुणानि च सूक्तानि पठेयोर्द्विजसत्तमाः वेदी मध्ये मण्डलं च पद्ममत्र प्रशस्यते तन्मध्ये पूजयेच्चम्भुं ब्रह्माणं केशवं तथा मत्स्यकमाठमण्डूकान् वेद्यामध्ये दिवासयेत् मित्रमित्रोऽसि भूतानां धनदो धनकाङ्क्षिणाम् वैद्यो रोगाभिभूतानां शरण्यशरणार्थिनाम् अनेनैव हि मन्त्रेण वरुणाय विसर्जयेत् आदौ च वाहयेद्देवम् अनेनैव विशेषतः नमस्ते विश्वगुप्तय नमो विष्णो अपाम्पते सान्निध्यं कुरु देवेश समुद्रे यद्वदत्र वै ततस्तु दक्षिणदेय ब्राह्मणानां नराधिप गौस्थापकाय दातव्यं भोजनं चानिवारितं सर्वेषामेव दातव्यम् एष पौराणिको विधिः शराय आगतं तोयं समुद्रं प्रथमं स्मृतम् विपाने वा तडागे वा संस्थितं तद्भवेच्छुचे वापि कोप तडागे वा स्थितं तु प्रथमं जलम् अपेयं तु भवेत् सर्वं तज्जलं सोत्तिका समम् समुद्रोऽपि कौन्तेय देवयो निरपाम्पतिः कुशाग्रेणापि रभसा न स्पृष्टव्यस्त्वसंस्कृतः अग्निश्च तेजो मृडयाथ देहे रेथोधा विष्णोरमृतस्य नाभिः एवं ब्रुवन् पाण्डव सत्यवाक्यम् ततो वगाहेत पतिं नदीनाम् वैष्णवे मासी सम्प्राप्ते नक्षत्रे वारुणे तथा अर्घ्यं प्रदद्यात् भक्त्या तो तस्मिन् काले महोदधेः स्नात्वा तो विधिवन्मन्त्रीः सागरे तो समाहितः फलमूलाक्षतैर्भक्ष्यैस्तथार्घ्यं सम्प्रकल्पयेत् अपि जन्म सहस्रं तो यत्पापं कुरुते नरः मुच्यते सर्वपापेभ्यः स्नात्वा तो लवणाम्भसि विधिज्ञेन तो कर्तव्यं ब्राह्मणेन यथाविधि कर्तकारयिता चैव उभौ तु स्वर्गगामिनो विधिं त्वेन मजानानो यः कुर्याद् अर्थमोहितः कर्तकारयिता चैव उभौ नरकगामिनो यो न कारयते शान्तिं तडागाद् येषु कर्मसु
तस्य तन्निष्फलं सर्वम् उक्तं बीजमिवोषरे सर्वरत्नमयं दिव्यं चन्द्रार्कसदृशप्रभं विमानं तेजसा युक्तम् आरोहेत् पुण्यकर्मकृत् कश्चित् पिबति ततोऽयं निपानस्थं ततोऽञ्जलिम् ब्राह्मणो वा यतिर्गौर्वा येन कर्ता न सीदति उत्सृष्टे कृतकृत्यस्तु सुहृत् कुर्यान् महोत्सवम् महाभोज्यं महोत्सर्गं यजमानो देनाष्टकम् करकर्मणो वापि सूत्रधारादयो नराः इष्टपूर्तेन धर्मेण तेऽपि स्वर्गं प्रयान्ति खन्यमाने महीभागे प्राणिनो ये क्षयं गताः चित्रेव देवकूटार्थे ते सर्वे त्रिदिवं गताः धेनोस्तु रामकोपाणे यावन्तीह नरोत्तमा तावद्वर्षसहस्राणि वर्षकोटिशतानि च कोटिर्युगसहस्राणां स्वर्गे तिष्ठेत् तडागकृत् चेत्तस्य पितरः केचिन्नरकं समुपागताः तांस्तुत्तरयते सर्वानात्मानं च महीपते आस्फोटयन्ति पितरो वल्गन्ति प्रपीतामहाः अपि न स कुले जातो यस्तडागं करिष्यति सर्वस्वेनापि कौन्तेये भूमिष्ठमुदकं कुरु कुलानि तारयेत् सप्त यत्र गौर्वित्रोषि भवेत् एवं वर्षशतेनापि कृत्तिका विहरी वने मासं चेत् गृहे कोटे क्षणध्वंसी धनस्य हि तडागं देवभवनं वापि वृक्षो घनच्छदः चतुर्थकं फलं प्राप्तं करितेऽस्मिंश्चतुष्टये यथा मातु समाचष्टे पुत्रशीलं स्वकैर्गुणैः तथा स्वादीन च जलं कर्तु सर्वं शुभाशुभम् अतः शुभगतं द्रव्यं तडागादिषु लापयेत् धन्यस्य पान्था सम्प्राप्य तडागं वृक्षमण्डितम् पीत्वा पपादपतले विश्रमन्ति रमन्ति च मारुतोद्भूतवीच्यग्रैः करैकमलमण्डितम् अभ्यागताय सुधिया तडागाद्यं प्रकल्पितम् सामान्यं सर्वभूतेभ्यो येन भूमिगतं जलं तरितं कारितं तेन सुपुत्रेण कुलद्वयं मूर्तं स्वभावतः सिद्धिम् इष्टं मन्त्रप्रदर्शितम् इष्टपूर्ते कृते राजन् कृतकृत्य पुमान् भवेत् उन्नता वात्त निम्ना वा कीर्तिर्येन प्रकाशिता तेन त्रैलोक्यचन्द्रेण जननी पार्थपुत्रिणी त्रितयं निघ्नतां नेयं त्रितयं चोन्नतिं परां तडागमथ यो भूमौ देवालयं कृति यः कारयति लोकेऽस्मिन् कीर्तिस्तस्यामला भवेत् स जीवति स एवैकः स भवेत् अजरामरः
उपेतानामपि दिवं स निबन्धविधायिनाम् आस्त इव निरातङ्कं तस्य कीर्तिमयं वपुः तावत् स्वर्गे स रमते यावत् कीर्तिरनश्वरा तावत्तिलाया मध्यास्ते सुकृती वै बोधं पदम् हंसास्यक्षिप्तनील्यग्रं पद्मिने खण्डमण्डितं पीयमानं महाग्रामैर्धन्या पश्यन्ति स्वं सरः घटैरञ्जलिभिर्वक्त्रैर्यस्य वाटी पुटैर्जलं पिबन्ति जन्तवः सर्वे किमन्यत्तस्य वर्णयेत् पिबन्ति जन्तवः सर्वे किमन्यत्तस्य वर्ण्यते तडागं नगरोपान्ते धन्यस्य किल जायते उभयोरर्थसंसिद्धिर्दृष्टकर्तुर्जनस्य च येषां देवकुलं तत्तो निष्पद्येत सरस्तटे अभीष्टदेवतायुक्तं तेषां पार्थः किमुच्यते न भवन्तीष्टिका यावद्द्रोणी वा भूमि सन्निभा स्वर्गे महीयते तावत् कारको देववेश्मनः भोग्यस्थाने कृतकोपः सुस्वादो सलीलस्तथा दृढरज्जुः समयुक्तः पुनात्या सप्तमं कुलम् यस्य स्वादो जलं कोपे पिबन्ति सततं जनाः किं तेन न कृतं पुण्यं सवसत्वोपकारिणा यः प्रसादान् रचयति शुभान् देवतानां तडागे कीर्तिस्तस्य भ्रमति विपुला वंशमार्गानुयाता दिव्यान् भोगान् भजति च सदा कारकश्च प्रमेयान् भुक्त्वा सौख्यं पुनरपि च भवेत् चक्रवर्ती पृथिव्याम् तेषां तडागाने बहूदकानि कोपाश्च यूपाश्च प्रतिश्रयाश्च अन्नप्रदानं मधुरा च वाणी यमस्य ते निर्वचने भवन्ति यमस्य ते निर्वचने भवन्ति इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे वापीकोपतडागोत्सर्गविधिवर्णनं नाम 27 उत्तरशततमोऽध्यायः।